एकाशीतितमं दशकम् 81 नरकासुरस्य मुक्तिः सुभद्राहरणञ्च। स्निग्धां मुग्धां सततमपि तां लालयन् सत्यभामां यातो भूयः खलु तया याज्ञसेनी विवाहम् पार्थप्रीत्यै पुनरपि मनाग अस्थितो हस्तिपूर्यां शक्रप्रस्थं पुरमपि विभो संविधाय गतो भूः। भद्रां भद्रां भवदवरजां कौरवेणार्थ्यमानां त्वद्वाचा तामहृतकुहना मस्करी शक्रसूनुः तत्र क्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः। तत्र क्रीडन्नपि च यमुनाकूलदृष्टां गृहीत्वा तां कालिन्दीं नगरमगमः खाण्डवप्रीणिताग्निः भ्रातृत्रस्तां प्रणयविवशां देवपैतृष्वसेयीं राज्ञां मध्ये सपदि जहृषे मित्रविन्दामवन्तीम्। सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनां तां बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात् भद्रां नाम प्रदधुरथ ते देवसन्तर्धनाद्याः तत्सोदर्या वरद भवतः सापि पैतृष्वसेयी। पार्थाद्यैरप्यकृतलवनं तोयमात्राभिलक्ष्यं लक्ष्यं छित्त्वा शपरमवृथाः लक्ष्मणां मद्रकन्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथ त्वं सुरपतिगिरा भौमदुश्चेष्टितानि। स्मृतायातं पक्षिप्रवरमधिरूढस्त्वमगमः वहन्नङ्के भामाम् उपवनमिवारातिभवनं विभिन्धन् दुर्गाणि त्रुटितपृतना शोणितरसैः पुरं तावत् प्राग्ज्योतिषम् अकुरुता शोणितपुरम्। मुरस्त्वां पञ्चास्यो जलधिवनमध्या दुदपतत् सचक्रे चक्रेण प्रदलितशिरामंशु भवता चतुर्दन्तैः दन्तावलपतिभिरिन्धानस्मरं रथाङ्गेन चित्वा नरकमकरोस्तीर्णनरकम्। स्तुतो भूम्या राज्यं सपदि भगदत्तेस्य तनये गजं चैकं दत्त्वा प्रजिगयिथ नागान् निजपुरीं खलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणामपि च धनराशिञ्च विपुलम्। भौमापाहृतकुण्डलं तददितेः दातुं प्रयातो दिवं शक्राद्यैर्महितः समं दयितया द्युस्त्रीषु दत्तह्रिया हृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमः ततु श्रीमददोष ईदृश इति व्याख्यातुमेवाकृताः। कल्पद्रुं सत्यभामा भवनभुवि सृजन् व्यष्टसाहस्रयोषाः स्वीकृत्य प्रत्यगारं विहितबहुवपुः लालयन् खेलिभेदैः आश्चर्यान्नारदालोकित विविधगतिः तत्र तत्रापि गेहे
भूयः सर्वासु कुर्वन् दश दश तनयान् पाहि वातालयेश। ॐ श्री हरये नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन् नमस्ते।